अथ श्रीचन्द्राष्टोत्तरशतनामस्तोत्रम् अथ वक्ष्ये शशिस्तोत्रम् तच्छृणुस्वमुदान्वितः। चन्द्रोऽमृतमयः श्वेतो विधुर्विमलरूपवान् विशालमण्डलः श्रीमान् पीयूषकिरणः करी द्विजराजः शशधरः शशि शिवशिरोगृहः क्षीराब्दितनयो दिव्यो महात्मामृतवर्षणः रात्रिनाथो ध्वान्तहर्ता निर्मलो लोकलोचनः चक्षुराह्लादजनक स्ताराक्पतिर्खण्डितः षोडशात्मा कलानाथो मदनः कामवल्लभः हंसः स्वामी क्षीणवृद्धो गौरः सततसुन्दरः मनोहरो देवभोग्यो ब्रह्मकर्म विवर्धनः देवप्रियो वेदकर्म कर्ता हर्ता हरो हरिः ऊर्ध्ववासी निशानाथः शृङ्गारभावकर्षणः मुक्तिद्वारं शिवात्मा च तिथिकर्ता कलानिधिः ओषधीपतिरब्जश्च सोमो जैवात्रिकः शुचिः मृगाङ्कोऽग्लः पुण्यनामा चित्रकर्मासुरार्चितः रोहिणीशो बुधपिता आत्रेयः पुण्यकीर्तकः निरामयो मन्त्ररूपः सत्यो राजा धनप्रदः सौन्दर्यदायको दाता राहुग्रासपराङ्मुखः शरण्यः पार्वती भाल भूषणं भगवानपि पुण्यारण्यप्रियः पूर्णः पूर्णमण्डलमण्डितः हास्यरूपो हास्यकर्ता शुद्धः शुद्धस्वरूपकः शरत्कालपरिप्रीतः शारदः कुमुदप्रियः शुमणिर्दक्षजामाता शक्ष्मारिः पापमोचनः इन्दुः कलङ्कनाशी च सूर्यसङ्गपमण्डितः सूर्योद्भूतः सूर्यगतः सूर्यप्रियपरः परः स्निग्धरूपः प्रसन्नश्च मुक्ताकर्पूरसुन्दरः जगदाह्लादसन्दर्शो ज्योतिः शास्त्रप्रमाणकः सूर्याभावदुःखहर्ता वनस्पतिगतः कृते यज्ञरूपो यज्ञभागी वैद्यो विद्याविशारदः रश्मिकोटिर्दीप्तिकारी गौरभानुरिति द्विज नाम्नामष्टोत्तरशतं चन्द्रस्य पापनाशनं चन्द्रोदये पठेद्यस्तु स तु सौन्दर्यवान् भवेत् पौर्णमास्यां पठेदेतं स्तवं दिव्यं विशेषतः स्तवस्यास्य प्रसादेन त्रिसन्ध्या पठितस्य च सदा प्रासादतिष्ठन्ति ब्राह्मणाश्च द्विजोत्तम श्राद्धे चापि पठेदेतं स्तवं पीयूषरूपिणं तत्तु श्राद्धमनन्तं च कलानाथ प्रसादतः दुःस्वप्ननाशनं पुण्यं दाहज्वरविनाशनं ब्राह्मणाद्यः पठेयुस्तु स्त्रीशूद्राः शृणुयुस्तथा चन्द्रस्य शृणुनामानि शुभदानि महीपते यानि श्रुत्वा नरो दुःखमुच्यते नात्र संशयः सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः शशिहिमकरो राजा द्विजराजो निशाकरः आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः जैवात्रिको रमा भ्राता क्षीरोदार्णवसम्भवः नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा। अथ वक्ष्ये शशिस्तोत्रम् तच्छृणुस्वमुदान्वितः। चन्द्रोऽमृतमयः श्वेतो विधुर्विमलरूपवान् विशालमण्डलः श्रीमान् पीयूषकिरणः करी द्विजराजः शशधरः शशि शिवशिरोगृहः
क्षीराब्दितनयो दिव्यो महात्मामृतवर्षणः रात्रिनाथो ध्वान्तहर्ता निर्मलो लोकलोचनः चक्षुराह्लादजनक स्ताराक्पतिर्खण्डितः षोडशात्मा कलानाथो मदनः कामवल्लभः हंसः स्वामी क्षीणवृद्धो गौरः सततसुन्दरः मनोहरो देवभोग्यो ब्रह्मकर्म विवर्धनः देवप्रियो वेदकर्म कर्ता हर्ता हरो हरिः ऊर्ध्ववासी निशानाथः शृङ्गारभावकर्षणः मुक्तिद्वारं शिवात्मा च तिथिकर्ता कलानिधिः ओषधीपतिरब्जश्च सोमो जैवात्रिकः शुचिः मृगाङ्कोऽग्लः पुण्यनामा चित्रकर्मासुरार्चितः रोहिणीशो बुधपिता आत्रेयः पुण्यकीर्तकः निरामयो मन्त्ररूपः सत्यो राजाधनप्रदः सौन्दर्यदायको दाता राहुग्रासपराङ्मुखः शरण्यः पार्वतीभाल भूषणं भगवानपि पुण्यारण्यप्रियः पूर्णः पूर्णमण्डलमण्डितः हास्यरूपो हास्यकर्ता शुद्धः शुद्धस्वरूपकः शरत्कालपरिप्रीतः शारदः कुमुदप्रियः शुमणिर्दक्षजामाता शक्ष्मारिः पापमोचनः इन्दुः कलङ्कनाशी च सूर्यसङ्गपमण्डितः सूर्योद्भूतः सूर्यगतः सूर्यप्रियपरः परः स्निग्धरूपः प्रसन्नश्च मुक्ताकर्पूरसुन्दरः जगदाह्लादसन्दर्शो ज्योतिःशास्त्रप्रमाणकः सूर्याभावदुःखहर्ता वनस्पतिगतः कृते यज्ञरूपो यज्ञभागी वैद्यो विद्याविशारदः रश्मिकोटिर्दीप्तिकारी गौरभानुरिति द्विज नाम्नामष्टोत्तरशतं चन्द्रस्य पापनाशनं चन्द्रोदये पठेद्यस्तु स तु सौन्दर्यवान् भवेत् पौर्णमास्यां पठेदेतं स्तवं दिव्यं विशेषतः स्तवस्यास्य प्रसादेन त्रिसन्ध्या पठितस्य च सदा प्रासादतिष्ठन्ति ब्राह्मणाश्च द्विजोत्तम श्राद्धे चापि पठेदेतं स्तवं पीयूषरूपिणं तत्तु श्राद्धमनन्तं च कलानाथप्रसादतः दुःस्वप्ननाशनं पुण्यं दाहज्वरविनाशनं ब्राह्मणाद्यः पठेयुस्तु स्त्रीशूद्राः शृणुयुस्तथा चन्द्रस्य शृणुनामानि शुभदानि महीपते यानि श्रुत्वा नरो दुःखमुच्यते नात्र संशयः सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः शशिहिमकरो राजा द्विजराजो निशाकरः आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः जैवात्रिको रमा भ्राता क्षीरोदार्णवसम्भवः नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा अथ वक्ष्ये शशिस्तोत्रं तच्छृणुस्व मुदान्वितः चन्द्रोऽमृतमयः श्वेतो विधुर्विमलरूपवान् विशालमण्डलः श्रीमान् पीयूषकिरणः करी द्विजराजः शशधरः शशिशिवशिरोग्रहः क्षीराब्दितनयो दिव्यो महात्मामृतवर्षणः रात्रिनाथो ध्वान्तहर्ता निर्मलो लोकलोचनः चक्षुराह्लादजनक स्ताराक्पतिर्खण्डितः षोडशात्मा कलानाथो मदनः कामवल्लभः हंसः स्वामी क्षीणवृद्धो गौरः सततसुन्दरः
मनोहरो देवभोग्यो ब्रह्मकर्म विवर्धनः देवप्रियो वेदकर्म कर्ता हर्ता हरो हरिः ऊर्ध्ववासी निशानाथः शृङ्गारभावकर्षणः मुक्तिद्वारं शिवात्मा च तिथिकर्ता कलानिधिः ओषधीपतिरब्जश्च सोमो जैवात्रिकः शुचिः मृगाङ्कोऽग्लः पुण्यनामा चित्रकर्मासुरार्चितः रोहिणीशो बुधपिता आत्रेयः पुण्यकीर्तकः निरामयो मन्त्ररूपः सत्यो राजा धनप्रदः सौन्दर्यदायको दाता राहुग्रासपराङ्मुखः शरण्यः पार्वती भाल भूषणं भगवानपि पुण्यारण्यप्रियः पूर्णः पूर्णमण्डलमण्डितः हास्यरूपो हास्यकर्ता शुद्धः शुद्धस्वरूपकः शरत्कालपरिप्रीतः शारदः कुमुदप्रियः शुमणिर्दक्षजामाता शक्ष्मारिः पापमोचनः इन्दुः कलङ्कनाशी च सूर्यसङ्गपमण्डितः सूर्योद्भूतः सूर्यगतः सूर्यप्रियपरः परः स्निग्धरूपः प्रसन्नश्च मुक्ताकर्पूरसुन्दरः जगदाह्लादसन्दर्शो ज्योतिःशास्त्रप्रमाणकः सूर्याभावदुःखहर्ता वनस्पतिगतः कृते यज्ञरूपो यज्ञभागी वैद्यो विद्याविशारदः रश्मिकोटिर्दीप्तिकारी गौरभानुरिति द्विज नाम्नामष्टोत्तरशतं चन्द्रस्य पापनाशनं चन्द्रोदये पठेद्यस्तु स तु सौन्दर्यवान् भवेत् पौर्णमास्यां पठेदेतं स्तवं दिव्यं विशेषतः स्तवस्यास्य प्रसादेन त्रिसन्ध्या पठितस्य च सदा प्रासादतिष्ठन्ति ब्राह्मणाश्च द्विजोत्तम श्राद्धे चापि पठेदेतं स्तवं पीयूषरूपिणं तत्तु श्राद्धमनन्तं च कलानाथप्रसादतः दुःस्वप्ननाशनं पुण्यं दाहज्वरविनाशनं ब्राह्मणाद्यः पठेयुस्तु स्त्रीशूद्राः शृणुयुस्तथा चन्द्रस्य शृणुनामानि शुभदानि महीपते यानि श्रुत्वा नरो दुःखमुच्यते नात्र संशयः सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः शशिहिमकरो राजा द्विजराजो निशाकरः आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः जैवात्रिको रमा भ्राता क्षीरोदार्णवसम्भवः नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा अथ वक्ष्ये शशिस्तोत्रं तच्छृणुस्व मुदान्वितः चन्द्रो मृतमयः श्वेतो विधुर्विमलरूपवान् विशालमण्डलः श्रीमान् पीयूषकिरणः करी द्विजराजः शशधरः शशिशिवशिरोग्रहः क्षीराब्दितनयो दिव्यो महात्मामृतवर्षणः रात्रिनाथो ध्वान्तहर्ता निर्मलो लोकलोचनः चक्षुराह्लादजनक स्ताराक्पतिर्खण्डितः षोडशात्मा कलानाथो मदनः कामवल्लभः हंसः स्वामी क्षीणवृद्धो गौरः सततसुन्दरः मनोहरो देवभोग्यो ब्रह्मकर्म विवर्धनः देवप्रियो वेदकर्म कर्ता हर्ता हरो हरिः ऊर्ध्ववासी निशानाथः शृङ्गारभावकर्षणः मुक्तिद्वारं शिवात्मा च तिथिकर्ता कलानिधिः ओषधीपतिरब्जश्च सोमो जैवात्रिकः शुचिः
मृगाङ्कोऽग्लः पुण्यनामा चित्रकर्मासुरार्चितः रोहिणीशो बुधपिता आत्रेयः पुण्यकीर्तकः निरामयो मन्त्ररूपः सत्यो राजा धनप्रदः सौन्दर्यदायको दाता राहुग्रासपराङ्मुखः शरण्यः पार्वतीभाल भूषणं भगवानपि पुण्यारण्यप्रियः पूर्णः पूर्णमण्डलमण्डितः हास्यरूपो हास्यकर्ता शुद्धः शुद्धस्वरूपकः शरत्कालपरिप्रीतः शारदः कुमुदप्रियः शुमणिर्दक्षजामाता शक्ष्मारिः पापमोचनः इन्दुः कलङ्कनाशी च सूर्यसङ्गपमण्डितः सूर्योद्भूतः सूर्यगतः सूर्यप्रियपरः परः स्निग्धरूपः प्रसन्नश्च मुक्ताकर्पूरसुन्दरः जगदाह्लादसन्दर्शो ज्योतिःशास्त्रप्रमाणकः सूर्याभावदुःखहर्ता वनस्पतिगतः कृते यज्ञरूपो यज्ञभागी वैद्यो विद्याविशारदः रश्मिकोटिर्दीप्तिकारी गौरभानुरिति द्विज नाम्नामष्टोत्तरशतं चन्द्रस्य पापनाशनं चन्द्रोदये पठेद्यस्तु स तु सौन्दर्यवान् भवेत् पौर्णमास्यां पठेदेतं स्तवं दिव्यं विशेषतः स्तवस्यास्य प्रसादेन त्रिसन्ध्या पठितस्य च सदा प्रासादतिष्ठन्ति ब्राह्मणाश्च द्विजोत्तम श्राद्धे चापि पठेदेतं स्तवं पीयूषरूपिणं तत्तु श्राद्धमनन्तं च कलानाथप्रसादतः दुःस्वप्ननाशनं पुण्यं दाहज्वरविनाशनं ब्राह्मणाद्यः पठेयुस्तु स्त्रीशूद्राः शृणुयुस्तथा चन्द्रस्य शृणुनामानि शुभदानि महीपते यानि श्रुत्वा नरो दुःख मुच्यते नात्र संशयः सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः शशिहिमकरो राजा द्विजराजो निशाकरः आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः जयवात्रिको रमा भ्राता क्षीरोदार्णवसम्भवः नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा अथ वक्ष्ये शशिस्तोत्रं तच्छृणुस्व मुदान्वितः चन्द्रोऽमृतमयः श्वेतो विधुर्विमलरूपवान् विशालमण्डलः श्रीमान् पीयूषकिरणः करी द्विजराजः शशधरः शशिशिवशिरोग्रहः क्षीराब्दितनयो दिव्यो महात्मामृतवर्षणः रात्रिनाथो ध्वान्तहर्ता निर्मलो लोकलोचनः चक्षुराह्लादजनक स्ताराक्पतिर्खण्डितः षोडशात्मा कलानाथो मदनः कामवल्लभः हंसः स्वामी क्षीणवृद्धो गौरः सततसुन्दरः मनोहरो देवभोग्यो ब्रह्मकर्म विवर्धनः देवप्रियो वेदकर्म कर्ता हर्ता हरो हरिः ऊर्ध्ववासी निशानाथः शृङ्गारभावकर्षणः मुक्तिद्वारं शिवात्मा च तिथिकर्ता कलानिधिः ओषधीपतिरब्जश्च सोमो जैवात्रिकः शुचिः मृगाङ्कोऽग्लः पुण्यनामा चित्रकर्मासुरार्चितः रोहिणीशो बुधपिता आत्रेयः पुण्यकीर्तकः निरामयो मन्त्ररूपः सत्यो राजा धनप्रदः सौन्दर्यदायको दाता राहुग्रासपराङ्मुखः शरण्यः पार्वतीभाल भूषणं भगवानपि
पुण्यारण्यप्रियः पूर्णः पूर्णमण्डलमण्डितः हास्यरूपो हास्यकर्ता शुद्धः शुद्धस्वरूपकः सरतकालपरिप्रीतः शारदः कुमुदप्रियः शुमणिर्दक्षजामाता शक्ष्मारिः पापमोचनः इन्दुः कलङ्कनाशी च सूर्यसङ्गपमण्डितः सूर्योद्भूतः सूर्यगतः सूर्यप्रियपरः परः स्निग्धरूपः प्रसन्नश्च मुक्ताकर्पूरसुन्दरः जगदाह्लादसन्दर्शो ज्योतिः शास्त्रप्रमाणकः सूर्याभावदुःखहर्ता वनस्पतिगतः कृते यज्ञरूपो यज्ञभागी वैद्यो विद्याविशारदः रश्मिकोटिर्दीप्तिकारी गौरभानुरिति द्विज नाम्नामष्टोत्तरशतं चन्द्रस्य पापनाशनं चन्द्रोदये पठेद्यस्तु स तु सौन्दर्यवान् भवेत् पौर्णमास्यां पठेदेतं स्तवं दिव्यं विशेषतः स्तवस्यास्य प्रसादेन त्रिसन्ध्या पठितस्य च सदा प्रासादतिष्ठन्ति ब्राह्मणाश्च द्विजोत्तम श्राद्धे चापि पठेदेतं स्तवं पीयूषरूपिणं तत्तु श्राद्धमनन्तं च कलानाथप्रसादतः दुःस्वप्ननाशनं पुण्यं दाहज्वरविनाशनं ब्राह्मणाद्यः पठेयुस्तु स्त्रीशूद्राः शृणुयुस्तथा चन्द्रस्य शृणुनामानि शुभदानि महीपते यानि श्रुत्वा नरो दुःखमुच्यते नात्र संशयः सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः शशिहिमकरो राजा द्विजराजो निशाकरः आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः जयवात्रिको रमा भ्राता क्षीरोदार्णवसम्भवः नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा अथ वक्ष्ये शशिस्तोत्रं तच्छृणुस्व मुदान्वितः चन्द्रोऽमृतमयः श्वेतो विधुर्विमलरूपवान् विशालमण्डलः श्रीमान् पीयूषकिरणः करी द्विजराजः शशधरः शशिशिवशिरोगृहः क्षीराब्दितनयो दिव्यो महात्मामृतवर्षणः रात्रिनाथो ध्वान्तहर्ता निर्मलो लोकलोचनः चक्षुराह्लादजनक स्ताराक्पतिर्खण्डितः षोडशात्मा कलानाथो मदनः कामवल्लभः हंसः स्वामी क्षीणवृद्धो गौरः सततसुन्दरः मनोहरो देवभोग्यो ब्रह्मकर्म विवर्धनः देवप्रियो वेदकर्म कर्ता हर्ता हरो हरिः ऊर्ध्ववासी निशानाथः शृङ्गारभावकर्षणः मुक्तिद्वारं शिवात्मा च तिथिकर्ता कलानिधिः ओषधीपतिरब्जश्च सोमो जैवात्रिकः शुचिः मृगाङ्कोऽग्लौः पुण्यनामा चित्रकर्मासुरार्चितः रोहिणीशो बुधपिता आत्रेयः पुण्यकीर्तकः निरामयो मन्त्ररूपः सत्यो राजा धनप्रदः सौन्दर्यदायको दाता राहुग्रासपराङ्मुखः शरण्यः पार्वतीभाल भूषणं भगवानपि पुण्यारण्यप्रियः पूर्णः पूर्णमण्डलमण्डितः हास्यरूपो हास्यकर्ता शुद्धः शुद्धस्वरूपकः सरतकालपरिप्रीतः शारदः कुमुदप्रियः शुमणिर्दक्षजामाता शक्ष्मारिः पापमोचनः इन्दुः कलङ्कनाशी च सूर्यसङ्गपमण्डितः
सूर्योद्भूतः सूर्यगतः सूर्यप्रियपरः परः स्निग्धरूपः प्रसन्नश्च मुक्ताकरपूरसुन्दरः जगदाह्लादसन्दर्शो ज्योतिः शास्त्रप्रमाणकः सूर्याभावदुःखहर्ता वनस्पतिगतः कृति यज्ञरूपो यज्ञभागी वैद्यो विद्याविशारदः रश्मिकोटिर्दीप्तिकारी गौरभानुरिति द्विज नाम्नामष्टोत्तरशतं चन्द्रस्य पापनाशनं चन्द्रोदये पठेद्यस्तु स तु सौन्दर्यवान् भवेत् पौर्णमास्यां पठेदेतं स्तवं दिव्यं विशेषतः स्तवस्यास्य प्रसादेन त्रिसन्ध्या पठितस्य च सदा प्रासादतिष्ठन्ति ब्राह्मणाश्च द्विजोत्तम श्राद्धे चापि पठेदेतं स्तवं पीयूषरूपिणं तत्तु श्राद्धमनन्तं च कलानाथप्रसादतः दुःस्वप्ननाशनं पुण्यं दाहज्वरविनाशनं ब्राह्मणाद्यः पठेयुस्तु स्त्रीशूद्राः शृणुयुस्तथा चन्द्रस्य शृणुनामानि शुभदानि महीपते यानि श्रुत्वा नरो दुःखमुच्यते नात्र संशयः सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः शशिहिमकरो राजा द्विजराजो निशाकरः आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः जयवात्रिको रमा भ्राता क्षीरोदार्णवसम्भवः नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा अथ वक्ष्ये शशिस्तोत्रं तच्छृणुस्व मुदान्वितः चन्द्रोऽमृतमयः श्वेतो विधुर्विमलरूपवान् विशालमण्डलः श्रीमान् पीयूषकिरणः करी द्विजराजः शशधरः शशिशिवशिरोगृहः क्षीराब्दितनयो दिव्यो महात्मामृतवर्षणः रात्रिनाथो ध्वान्तहर्ता निर्मलो लोकलोचनः चक्षुराह्लादजनक स्ताराक्पतिर्खण्डितः षोडशात्मा कलानाथो मदनः कामवल्लभः हंसः स्वामी क्षीणवृद्धो गौरः सततसुन्दरः मनोहरो देवभोग्यो ब्रह्मकर्म विवर्धनः देवप्रियो वेदकर्म कर्ता हर्ता हरो हरिः ऊर्ध्ववासी निशानाथः शृङ्गारभावकर्षणः मुक्तिद्वारं शिवात्मा च तिथिकर्ता कलानिधिः ओषधीपतिरब्जश्च सोमो जैवात्रिकः शुचिः मृगाङ्कोऽग्लौः पुण्यनामा चित्रकर्मासुरार्चितः रोहिणीशो बुधपिता आत्रेयः पुण्यकीर्तकः निरामयो मन्त्ररूपः सत्यो राजाधनप्रदः सौन्दर्यदायको दाता राहुग्रासपराङ्मुखः शरण्यः पार्वतीभाल भूषणं भगवानपि पुण्यारण्यप्रियः पूर्णः पूर्णमण्डलमण्डितः हास्यरूपो हास्यकर्ता शुद्धः शुद्धस्वरूपकः शरत्कालपरिप्रीतः शारदः कुमुदप्रियः शुमणिर्दक्षजामाता शक्ष्मारिः पापमोचनः इन्दुः कलङ्कनाशी च सूर्यसङ्गपमण्डितः सूर्योद्भूतः सूर्यगतः सूर्यप्रियपरः परः स्निग्धरूपः प्रसन्नश्च मुक्ताकरपूरसुन्दरः जगदाह्लादसन्दर्शो ज्योतिः शास्त्रप्रमाणकः सूर्याभावदुःखहर्ता वनस्पतिगतः कृति यज्ञरूपो यज्ञभागी
वैद्यो विद्याविशारदः रश्मिकोटिर्दीप्तिकारी गौरभानुरिति द्विज नाम्नामष्टोत्तरशतं चन्द्रस्य पापनाशनं चन्द्रोदये पठेद्यस्तु स तु सौन्दर्यवान् भवेत् पौर्णमास्यां पठेदेतं स्तवं दिव्यं विशेषतः स्तवस्यास्य प्रसादेन त्रिसन्ध्या पठितस्य च सदा प्रासादतिष्ठन्ति ब्राह्मणाश्च द्विजोत्तम श्राद्धे चापि पठेदेतं स्तवं पीयूषरूपिणं तत्तु श्राद्धमनन्तं च कलानाथ प्रसादतः दुःस्वप्ननाशनं पुण्यं दाहज्वरविनाशनं ब्राह्मणाद्यः पठेयुस्तु स्त्रीशूद्राः शृणुयुस्तथा चन्द्रस्य शृणुनामानि शुभदानि महीपते यानि श्रुत्वा नरो दुःखमुच्यते नात्र संशयः सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः शशि हिमकरो राजा द्विजराजो निशाकरः आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः जयवात्रिको रमा भ्राता क्षीरोदार्णवसम्भवः नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा अथ वक्ष्ये शशिस्तोत्रं तच्छृणुस्व मुदान्वितः चन्द्रो मृतमयः श्वेतो विधुर्विमलरूपवान् विशालमण्डलः श्रीमान् पीयूषकिरणः करी द्विजराजः शशधरः शशि शिवशिरोगृहः क्षीराब्दितनयो दिव्यो महात्मामृतवर्षणः रात्रिनाथो ध्वान्तहर्ता निर्मलो लोकलोचनः चक्षुराह्लादजनक स्ताराक्पतिर्खण्डितः षोडशात्मा कलानाथो मदनः कामवल्लभः हंसः स्वामी क्षीणवृद्धो गौरः सततसुन्दरः मनोहरो देवभोग्यो ब्रह्मकर्म विवर्धनः देवप्रियो वेदकर्म कर्ता हर्ता हरो हरिः ऊर्ध्ववासी निशानाथः शृङ्गारभावकर्षणः मुक्तिद्वारं शिवात्मा च तिथिकर्ता कलानिधिः ओषधीपतिरब्जश्च सोमो जैवात्रिकः शुचिः मृगाङ्कोऽग्लौः पुण्यनामा चित्रकर्मासुरार्चितः रोहिणीशो बुधपिता आत्रेयः पुण्यकीर्तकः निरामयो मन्त्ररूपः सत्यो राजाधनप्रदः सौन्दर्यदायको दाता राहुग्रासपराङ्मुखः शरण्यः पार्वतीभाल भूषणं भगवानपि पुण्यारण्यप्रियः पूर्णः पूर्णमण्डलमण्डितः हास्यरूपो हास्यकर्ता शुद्धः शुद्धस्वरूपकः शरत्कालपरिप्रीतः शारदः कुमुदप्रियः शुमणिर्दक्षजामाता शक्ष्मारिः पापमोचनः इन्दुः कलङ्कनाशी च सूर्यसङ्गपमण्डितः सूर्योद्भूतः सूर्यगतः सूर्यप्रियपरः परः स्निग्धरूपः प्रसन्नश्च मुक्ताकर्पूरसुन्दरः जगदाह्लादसन्दर्शो ज्योतिः शास्त्रप्रमाणकः सूर्याभावदुःखहर्ता वनस्पतिगतः कृते यज्ञरूपो यज्ञभागी वैद्यो विद्याविशारदः रश्मिकोटिर्दीप्तिकारी गौरभानुरिति द्विज नाम्नामष्टोत्तरशतं चन्द्रस्य पापनाशनं चन्द्रोदये पठेद्यस्तु स तु सौन्दर्यवान् भवेत् पौर्णमास्यां पठेदेतं स्तवं दिव्यं विशेषतः स्तवस्यास्य प्रसादेन
त्रिसन्ध्या पठितस्य च सदा प्रासादतिष्ठन्ति ब्राह्मणाश्च द्विजोत्तम श्राद्धे चापि पठेदेतं स्तवं पीयूषरूपिणं तत्तु श्राद्धमनन्तं च कलानाथ प्रसादतः दुःस्वप्ननाशनं पुण्यं दाहज्वरविनाशनं ब्राह्मणाद्यः पठेयुस्तु स्त्रीशूद्राः शृणुयुस्तथा चन्द्रस्य शृणुनामानि शुभदानि महीपते यानि श्रुत्वा नरो दुःख मुच्यते नात्र संशयः सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः शशि हिमकरो राजा द्विजराजो निशाकरः आत्रेय इंदुः शीतांशु रोषधीशः कलानिधिः जयवात्रिको रमा भ्राता क्षीरोदार्णवसंभवः नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं ग्रहादीनां च सर्वेषां भवेत् चन्द्रबलं सदा।